హరే కృష్ణ. శ్రీమన్నారాయణీయము 36వ దశకము పరశురామావతార వర్ణనం. అత్రేః పుత్రతయా పురాత్వం అనసూయాయాం హి దత్తాభిధో జాతః శిష్య నిబంధతంద్రితమనాః స్वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हैहयमहि पालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिधा स्वेनैव चान्ते वधम्. कृष्ण सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषि तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रोरथसम्मदम्. कृष्ण लब्धाम्याय गणश्चतुर्दशवया गन्धर्वराजे मनाग् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथवरं माता च ते दाद्वरान्. कृष्ण पित्रा मातृमुदेस्तवा हृतवियद् धेनोर्निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरा आराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तदनुजत् चेदीमहास्तादिकं स्त्रादिकं प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमस्वाश्रमम्. कृष्ण आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुं सचिवं न्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनि प्राणक्षेपसरोषगोहत चमो चक्रेण वत्सो हृतः. कृष्ण शुक्रो जीविततातवाक्यचलिता क्रोधोऽथ सख्या समं बिभ्रत्यातपहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्तृकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ सम्प्रास्तुतः सङ्गरम्. कृष्ण पुत्रानामयुतेन सप्तदशभिः अक्षौहिणीभिर्महा सेनानीभिरनेकमित्रनिवहैर्व्याजृम्भिता योधनः सद्यस्त्वत्ककुठारबाणविदलन् निःशेषसैन्योत्करो भीतिप्रद्रुतनष्टशिष्टतनयः त्वामापतथैहयः. कृष्ण लीलावारितनर्मदा जलबला लङ्केशगर्वापहा श्रीमद्बाहुसहस्रमुक्तबहु शस्त्रास्त्रं निरुन्धन्नमुं चक्रे त्वय्यथ वैष्णवीभिविफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं चित्तसर्वदोषमवधि सोगात् परं ते पदम्. कृष्ण भूयोमर्षितहैहयात्मजगनैः ताते हते रेणुकाम् आघ्नानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृता विप्रद्रुह क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निहक्षत्रियां मेदिनीम्. कृष्ण तातो जीवनकृण्डृपालककुलं त्रिःसप्तकृत्वोजयन् सन्तर्प्याथ समन्तपञ्चकमहा रक्तहरदौघे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान्. कृष्ण
नस्यास्त्राणि महेन्द्रभूभृतितपः तन्वन् पुनर्मज्जितां गोकर्णावधिसागरेण धरणीं दृष्ट्वार्थितस्तापसैः ध्यातेश्वासधृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष मां కృష్ణ. పరశురామావతారము అను 36వ దశకం సమాప్తము. నవమ స్కంధ పరిచ్ఛేదము సమాప్తము. శ్రీహరే నమః. హరే కృష్ణ.